भगवते वासुदेवाय। मैत्रेय उवाच प्राजापत्यन्तु तत्तेजः परतेजोहनन्दितिः दधारवर्षाणि शतं शङ्कमानासुरार्दनात्। लोके तेन हता लोके लोकपाला हतौजसः न्यवेदयन् विश्वसृजेध्वान्तव्यतिकरन् दिशाम्। देवा ऊचुः तम एतद्विभो वेत्थ संविघ्नाय भृशम् न ह्यव्यक्तम् भगवतः कालेनास्पृष्टवर्त्मनः। देवदेव जगद्धातर्लोकनाथशिखामणे परेषामपरेषाम् त्वम् भूतानामसि भाववित्। नमो विज्ञानवीर्याय माययेदमुपेयुषे गृहीतगुणभेदाय नमस्ते व्यक्तयोनये। ये त्वानन्येन भावेन भावयन्त्यात्मभावनम् आत्मनि प्रोतभुवनम् परम् सदसदात्मकम्। तेषाम् सुपक्वयोगानाम् जितश्वासेन्द्रियात्मनाम् लब्धयुष्मत्प्रसादानाम् न कुतश्चित्पराभवः। यस्य वाचा प्रजाः सर्वा गावस्तन्त्येव यन्त्रिताः हरन्ति बलिमाजत्तास्तस्मै मुख्याय ते नमः। सत्वम् विधत्स्व शम्भूमं स्तमसा लुप्तकर्मणाम् अदभ्रदयया दृष्ट्या पन्नानर्हसीक्षितुम्। एष देवदितेर्गर्भवोजः काश्यपमर्पितम् दिशस्तिमिरजन् सर्वा वर्धतेऽग्निर्वैधसी। मैत्रेय उवाच सप्रहस्य महाबाहो भगवान् शब्दगोचरः प्रत्याचष्टात्मभूर्देवान् प्रीणन् रुचिरया गिरा। ब्रह्मोवाच मानसा मे सुतायुष्मत्पूर्वजाः सनकादयः चेरुर्विहाय सा लोकान् लोकेषु विगतस्पृहाः। त एकदा भगवतो वैकुण्ठस्यामलात्मनः ययुर्वैकुण्ठनिलयम् सर्वलोकनमस्कृतम्। वसन्ति यत्र पुरुषाः सर्वे वैकुण्ठमूर्तयः ये निमित्तनिमित्तेन धर्मेणाराधयन् हरिम्। यत्र चाद्यः पुमानास्ते भगवान् शब्दगोचरः सत्त्वम् विष्टभ्यविरजम् स्वानान्नो मृडयन् वृषः। यत्र नैश्रेयसन्नाम वनम् कामदुःखैर्द्रुमैः सर्वर्तु श्रीभिर्विभ्राजत्कैवल्यमिव मूर्तिमत्। वैमानिकाः सललनाश्चरितानि यत्र गायन्ति लोकशमलक्षपणानि भर्तुः। अन्तर्जलेनु विकसन्मधुमाधवीनाम् गन्धेन खण्डितधियोऽप्यनिलम् क्षिपन्तः। पारावतान्यभृतसारसचक्रवाकदात्योऽहंसशुकतित्तिरिबर्हिणाम् यः कोलाहलो विरमते चिरमात्रमुच्चैर्भृङ्गाधिपे हरिकथामिव गायमाने। मन्दारकुन्दकुरबोत्पलचम्पकार्णपुन्नागनागबकुलाम्बुजपारिजाताः गन्धेऽर्चिते तुलसिकाभरणेन तस्या यस्मिंस्तपःसु मनसो बहुमानयन्ति। यत्सङ्कुलम् हरिपदानतिमात्रदृष्टैर्वैदूर्यमारकत हेममयैर्विमानैः येषाम् बृहत्कटितटास्मितशोभिमुख्यः कृष्णात्मनान्नरज आदधुरुत्स्मयाद्यैः। श्रीरूपिणी क्वणयती चरणारविन्दम् लीलाम्बुजेन हरिसद्मनिमुक्तदोषा। संलक्ष्यते स्फटिककुड्यमुपेतहेम्नि सम्मार्जति वयदनुग्रहणेऽन्ययत्नः। वापीषु विद्रुमतटा स्वमलामृताप्सु प्रेष्यान्विता निजवने तुलसीभिरीशम् अभ्यर्चते स्वलकमुन्नसमीक्ष्य वक्त्रमुच्छेषितम् भगवतेऽत्यमताङ्गयच्छ्रीः। यन्न व्रजन्त्यघभिदो रचनानुवादाच्छृण्वन्ति येऽन्यविषयाः कुकथामतिघ्नीः। यास्तु श्रुता हतभगैर्नृभिरात्तसारास्तांस्तान् क्षिपन्त्यशरणेषु तमस्सु हन्त। येऽभ्यर्थितामपि च नो नृगतिम् प्रपन्ना ज्ञानम् च तत्त्वविषयम् सहधर्म यत्र
नाराधनं भगवतो वितरन्त्यमुष्य सम्मोहिता विततया बतमायजाते यच्च व्रजन्त्यनिमिषां वृषभानुवृत्त्या दूरे जमाह्युपरि न स्पृहणीयशीलाः भर्तुर्मिथः सुयशसः कथनानुरागवैक्लव्यबाष्पकलया पुलकीकृताङ्गाः तद्विश्वगुर्वधिकृतं भुवनैकवन्द्यं दिव्यं विचित्रविबुधाग्र्यविमानशोचिः आपुः परां मुदमपूर्वमुपेत्य योगमायाबलेन मुनयस्तदथो विकुण्ठम् तस्मिन्नतीत्य मुनयः षडसज्जमानाः कक्षाः समानवयसावध सप्तमायाम् देवावचक्षत गृहीतगदौ परार्ध्यकेयूरकुण्डलकिरीटविटङ्कवेशौ मत्तद्विरेभवनमालिकया निवीतो विन्यस्तयासितचतुष्टयबाहुमध्ये वक्त्रम्भुवा कुटिलया स्फुटनिर्गमाभ्यां रक्ते क्षणेन च मनाग्रभसन्दधानौ द्वार्येतयोर्निविशुर्मिषतोरपृष्ट्वा पूर्वा यथा पुरटवज्रकपाटिकायाः सर्वत्र ते मिषमया मुनयः स्वदृष्ट्या ये सञ्चरन्त्यविहता विगताभिशङ्काः तान् वीक्ष्य वातरशनांश्चतुरः कुमारान् वृद्धान् दशार्धवयसो विदितात्मतत्त्वान् वेत्रेण चास्खलयतामतदर्हणां स्तौ तेजो विहस्य भगवत्प्रतिकूलशीलौ ताभ्यां विशत्स्व निमिषेषु निषिध्यमानाः स्वर्हत्तमाह्यपि हरेः प्रतिहारपाभ्याम् ऊचुः सुहृत्तमदिदृक्षितभङ्ग ईषत्कामानुजेन सहसात उपप्लुताक्षाः मुनय ऊचुः को वामिहैत्य भगवत्परिचर्ययोच्चैस्तद्धर्मिणान्निवसतां विषमस्वभावः तस्मिन् प्रशान्तपुरुषे गतविग्रहे वाङ्को वात्मवत्कुहकयोः परिशङ्कनीयः न ह्यन्तरं भगवतीह समस्तकुक्षावात्मानमात्मनि नभो नभसीव धीराः पश्यन्ति यत्र युवयोः सुरलिङ्गिनोः किं व्युत्पादितं ह्युदरभेदि भयं यतोऽस्य तद्वाममुष्य परमस्य विकुण्ठभर्तुः कर्तुं प्रकृष्टमिह धीमहि मन्दधीभ्याम् लोकानितो व्रजतमन्तरभावदृष्ट्या पापीयसस्त्रज इमे रिपवोऽस्य यत्र तेषामितीरितमुभाववधार्य घोरन्तं ब्रह्मदण्डमनिवारणमस्त्रपूगैः सद्यो हरेरनुचरावुरुबिभ्यतस्तत्पादग्रहावपततामतिकातरेण भूयादघोनि भगवद्भिरकारिदण्डो यो नो हरेत सुरहेलनमप्यशेषम् मा वो नु तापकलया भगवत्स्मृतिघ्नो मोहो भवेदिह तु नौ व्रजतो रथोधः एवं तदैव भगवानरविन्दनाभस्वानां विबुध्य सततिक्रममार्यहृद्यः तस्मिन् ययौ परमहंसमहामुनीनामन्वेषणीयचरणौ चलयन् सहश्रीः तन्त्वागतं प्रतिहृतौ पैकं स्वपुंभिस्ते चक्षताक्षविषयं स्वसमाधिभाग्यम् हंसश्रिजोर्व्यजनयोः शिववायुलोलच्छुभ्रातपत्रशशिकेसरशीकराम्बुम् कृत्स्नप्रसादसुमुखं स्पृहणीयधामस्नेहावलोककलया हृदि संस्पृशन्तम् श्यामे पृथावुरसि शोभितया श्रिया स्वश्चूडामणिं सुभगयन्तमिवात्मधिष्ण्यम् पीतांशुके पृथुनितम्बिनि विस्फुरन्त्या काञ्च्यालिभिर्विरुतया वनमालया च वल्गुप्रकोष्ठबलजं विनता सुतां सेविन्यस्तहस्तमितरेण धुनानमब्जम् विद्युत्क्षिपन्मकरकुण्डलमण्डनार्हगण्डस्थलोन्नसमुखं मणिमत्किरीटम् दोर्दण्डषण्डविवरे हरतापरार्ध्यहारेण कन्धरगतेन च कौस्तुभेन अत्रोपसृष्टमिति चोत्स्मितमिन्दिराया स्वानान्धिया विरचितं बहुसौष्ठवाढ्यम् मह्यं भवस्य भवताञ्च भजन्तमङ्गन्नेमुर्निरीक्ष्य न वितृप्तदृशो मुदाकैः
तस्यारविन्दनयनस्य पदारविन्दकिञ्जल्कमिश्रतुलसीमकरन्दवायुः अन्तर्गतस्वविवरेण चकार तेषां संक्षोभमक्षरजुषामपि चित्ततन्वोः ते वामुष्यवदनासितपद्मकोशमुद्वीक्ष्य सुन्दरतराधरकुन्दहासम् लब्धाशिषः पुनरवेक्ष्य तदीयमङ्घ्रिद्वन्द्वन्नखारुणमणिश्रयणं निदध्युः पुंसां गतिं मृगजतामिह योगमार्गैर्ध्यानास्पदं बहुमतन्नयनाभिरामम् पुंस्नं वपुर्दर्शजानमनन्यसिद्धैरौत्पत्तिकैः समगृणन् युतमष्टभोगैः कुमारावूचुः योऽन्तर्हितो हृदि गतोऽपि दुरात्मनां त्वं सोऽद्यैव नो नयनमूलमनन्तराद्धः यर्ह्येव कर्णविवरेण गुहाङ्गतो नः पित्रानुवर्णितरहा भवदुद्भवेन तन्त्वां विदाम भगवन् परमात्मतत्त्वं सत्त्वेन सम्प्रतिरतिं रचयन्तमेषाम् यत्तेनुतापविदितैर्दृढभक्तियोगैरुद्ग्रन्थयो हृदि विदुर्मुनयो विरागाः नात्यन्तिकं विगणयन्त्यपि ते प्रसादं किं त्वन्यदर्पितभयं भ्रुव उन्नयैस्ते येऽङ्गत्वदङ्घ्रिशरणा भवतः कथायाः कीर्तन्यतीर्थयशसः कुशलारसज्ञाः कामं भवस्ववृजिनैर्निरजेषु नस्ताच्चेतोऽलिवद्यदि नुते पदयोरमेत वाचश्च नस्तुलसिवद्यदि तेऽङ्घ्रिशोभाः पूर्येत ते गुणगणैर्यदि कर्णरन्ध्रः प्रादुश्चकर्थयदिदं पुरुहूतरूपं तेनेश निर्वृतिमवापुरलन्दृशो नः तस्मा इदं भगवते नमजिद्विधेमयो नात्मनां दुहृदयो भगवान् प्रतीतः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे जयविजययोः सनकादिशापो नाम पञ्चदशोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।